श्री वेद पुरुषाय नमः, श्री सरस्वत्यै नमः। हरे ॐ मागरानन्द गणपति गुं हवामहे, प्रियाणन्द प्रियपति गुं वासो मम आहमजानि गर्भधम त्वमजासि गर्भधम्म। गायत्रे त्रिष्टुप् जागत्यानुष्टुप् पञ्चासाः बृहत्तुष्णीहा काकुत्सोचेभिः सम्यन्तु तव द्विपदा चतुष्पदा त्रिपदा जाश्च कटपदाः विछन्दा जाश्च सछन्दाः। सूचेभिः सम्यन्तु तव सहस्तो माः सहछन्दस आवृतः सह प्रमारिकयः सप्तदैव्याः पूर्वेकां पन्था मनोदृश्यधीर अन्नवालेभिरेरथयो नरसमिन्न जज्जाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमन् ज्योतिकान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्य पशो मणि क्रीडो ये क्रीडवन्त्यभिदते कुधीराः जदपूर्वं जचमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। जयानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु चष्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भूयानं भाविकियत पारिगृहेतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। जस्मिन् देशः सामजजो गुङ्गे जस्मिन् प्रतिष्ठिता रतनाभाविवाराः यस्मिंश्चितघुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुकारतिरसवानि वजन्मनुयाले नीयते भेषुभिर्वाजिन इव प्रतिष्ठन् जदजिरञ्जाभिष्टन् तन्मे मनः शिवसङ्कल्पमस्तु।